वयं त्रयोदश अध्याये 28तमश्लोकं पश्यामः। 27 पर्यन्तमेव दृष्टवन्तः। कुत्रचित् संख्याभेदः अस्ति, अहम् उक्तवान् गतसप्ताहे अपि 27 इति अपि अस्ति, कुत्रचित् 28 इति अस्ति। किमपि भवतु, संख्या विषये न चिन्तनीयम्। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्वविनश्यन्तं यः पश्यति स पश्यति। स्लाइड् न दृश्यते महोदय। स्लैड् न दृश्यते? ईमेल दृश्यते। अच्छा, इदानीं दृश्यते, समीचीनं। धन्यवादः। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्वविनश्यन्तं यः पश्यति स पश्यति। परन्तु तात्पर्यं दृश्यते, पदच्छेदः। सम्यक्। इदानीं श्लोकः। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्वविनश्यन्तं यः पश्यति स पश्यति। इदानीं वयं सर्वे मिलित्वा पठामः। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्वविनश्यन्तं यः पश्यति स पश्यति। पदच्छेदः। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यत्सु विनश्यन्तं विनश्यत्सु विनश्यन्तं यः पश्यति सः पश्यति। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्सु विनश्यन्तं यः पश्यति सः पश्यति। समम् इत्युक्ते समानं, समानरीत्या इत्यर्थः। सर्वेषु, सर्वत्र, सर्वस्थानेषु, सर्वेषु भूतेषु, सर्वप्राणिषु तिष्ठन्तं, तत्र यदस्ति तद् तत्र विद्यमानं परमेश्वरं, परमेश्वरम् अव परमेश्वरम् इति नास्ति, परमात्मानम् इत्यर्थः। परमेश्वरम् इत्युक्ते परमात्मानं। परमेश्वरः इति भगवान् शिवः इत्यर्थे नास्ति, अत्र परमात्मानम् इत्यर्थे अत्र परम् ईश्वरः यः अस्ति सः एव, तदेव परमात्मानं, परमात्मा इत्यर्थः। विनश्यत्सु
इत्युक्ते यद् नाशं भवति तद् म्रियमाणेषु यद् मरणं प्राप्नोति तत्र अविनश्यन्तं तत्र अपि नाशः न भवति तदेव तत्र अम्रियमाणं यः पश्यति यः तादृशरीत्या वीक्षणं करोति वीक्षते तत्रापि वीक्षते इति अस्ति वीक्षते सः पश्यति सः एव सम्यक् जानाति सः एव सम्यक् अवगच्छति इत्यर्थः सः एव सम्यक् सर्वं जानाति इति अन्वयः सर्वेषु भूतेषु समं तिष्ठन्तं विनश्यत्सु अविनश्यन्तं परमेश्वरः यः परमेश्वरं यः पश्यति सः पश्यति समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्सु विनश्यन्तं यः पश्यति स पश्यति सामान्यः अर्थः कः सर्वत्र सर्वप्राणिषु निखिलेषु प्राणिषु अविशेषेण विद्यमानं प्राणिषु म्रियमाणेषु अपि अम्रियमाणं परमात्मानं पश्यति सः एव सम्यक् पश्यति सः एव ज्ञानी न अन्यः सामान्य अर्थः श्लोकतः एव वयम् अवगन्तुं शक्नुमः समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम् इत्युक्ते सर्वत्र सर्वप्राणिषु अपि यः परमात्मा अस्ति परमेश्वरः अस्ति तं तद् सर्वं कीदृशमस्ति म्रियमाणः अस्ति किल म्रियमाण प्राणिषु तत्र अम्रियमाणः यः अस्ति तं पश्यन्ति तं यः पश्यति इत्युक्ते परमात्मदर्शनं यस्य भवति सः एव यथार्थज्ञानं प्राप्नोति सः एव यथार्थदर्शनं करोति इत्यर्थः सामान्यः अर्थः अवगतः इति चिन्तयामि वयम् अत्र भाष्ये किम् उक्तम् इति पश्यामः सामान्यः अर्थः कः सर्वत्र सर्ववस्तुषु अपि समरीत्या समं सर्वेषु भूतेषु सर्वत्र समानरीत्या किम् अस्ति कः अस्ति परमात्मा अस्ति तं सर्वत्र सर्वप्रपञ्च वस्तुषु अपि कीदृशानि वस्तूनि सन्ति तानि सर्वाणि वस्तूनि नाशं प्राप्नुवन्ति तत्र सर्वत्र अपि यः नाशरहितं परमात्मा तत्र अस्ति इति परमात्मानं तत्र पश्यति यदार्थं यदस्ति तस्य दर्शनं यः करोति सः एव यदार्थदर्शनं प्राप्नोति इति तस्य अर्थः भगवत्पादैः किम् उच्यते इति पश्यामः समं निर्विशेषं तिष्ठन्तं स्थितिं कुर्वन्तं क्वः क्व कः तादृशः अस्ति इति एकः प्रश्नं पृच्छति इत्युक्ते समं निर्विशेषं
तिष्ठन्तं स्थितिं कुर्वन्तं क्व इत्युक्ते कः अर्थः सर्वेषु भूतेषु ब्रह्मादिस्थावरान्तेषु प्राणिषु सर्वत्र सर्वेषु भूतेषु इत्युक्ते ब्रह्मादि ब्रह्म आरभ्य ब्रह्मतः स्थावर जंगम सर्वविध स्थानेषु किम् अस्ति तत्र सर्वत्र कम् पश्यन्ति इत्युक्ते कः इति वदति परमेश्वरं देहेन्द्रियमनोबुद्ध्यव्यक्तात्मनः अपेक्ष्य परमेश्वरः तं सर्वेषु भूतेषु समं तिष्ठन्तं तानि विशिष्टानि विनश्यत्सु इति तं परमेश्वरम् अविनश्यन्तम् इति भूतानां परमेश्वरस्य च अत्यन्तवैलक्षण्य प्रदर्शनार्थम् तत्र भाष्ये भगवत्पादैः किमुच्यते तत्र परमात्मा अनन्तरम् अन्य वस्तुषु कः भेदः अस्ति एकं नाशरहितः अस्ति तदेव सर्वत्र अस्ति इति यः अवगच्छति नाशरहितः परमात्मा एव सर्वत्र सर्वजन्तुषु सर्वप्राणिषु सर्वेषु भूतेषु इत्युक्ते ब्रह्मादि स्थावरान्तेषु प्राणिषु तद् एकमेव अस्ति इति यः अवगच्छति सः एव यथार्थदर्शनं प्राप्नोति इति तस्य अर्थविवरणं कृतवन्तः इत्युक्ते कः अर्थः सर्वत्र निर्विशेषरूपेण इत्युक्ते कः अर्थः कुत्रापि भेदः नास्ति तत्र वयं यदा प्राणिनां दर्शनं कुर्मः सर्वं भिन्नं भिन्नम् अस्ति खलु सर्वं पृथक् पृथक् दृश्यते किन्तु कुत्रापि भेदरहितः सः सर्वत्र तिष्ठति तस्य दर्शनं यः प्राप्नोति इत्युक्ते कुतः आरभ्य कियत्पर्यन्तं ब्रह्मादि स्थावरान्तेषु प्राणिषु सर्वत्र स्थावरं जङ्गमं यदस्ति सर्वत्रापि तद् अस्ति तत्र शरीर इन्द्रिय मनः बुद्धि अव्यक्तं जीवात्मा इतोपि अन्ते तदनन्तरम् एव इतोपि सर्वं श्रेष्ठरूपेण यदस्ति तादृशः ईश्वरः तादृशम् आत्मानम् अथवा ईश्वरं तादृशरीत्या एव इत्युक्ते नाशसहित वस्तूनां नाशरहित रूपेण तत्र सर्वत्र तिष्ठति तदेव यथार्थ वस्तु अस्ति तस्य एव दर्शनं प्राप्तव्यमस्ति तदेव प्राप्नोति यः सः एव यथार्थ दर्शकः तदेव अत्र उक्तमस्ति तदा पूर्वपक्षी एक प्रश्नं पृच्छति कथं सर्वेषां हि भावविकाराणां जनिलक्षणो भावविकारो मूलं जन्मान्तरकालभाविनः अन्ये सर्वे भावविकाराः विनाशान्ताः
विनाशात् परो न कश्चित् अस्ति भावविकारो भावाभावात् सति हि धर्मणि धर्मा भवन्ति। तद् कथम् इति पृच्छति। कः प्रश्नः? एकवस्तु तस्य उद्भवः अभवत्, तस्य निर्माणम् अभवत्। सर्वविकारस्य मूलं तदेव अस्ति, तद्वस्तु एव अस्ति। तस्य जननम् एव एक भावविकारः अस्ति। जनन अनन्तरं सर्वभावविकारमपि विनाशानन्तरं किमपि न भवति, अन्य भावविकाराः न भवन्ति। तस्य कारणं किम् इति वदति? तद् वस्तु एव गतम् इति कारणेन एव इति वदति। कस्य एते गुणाः आसन् तदस्ति चेदेव गुणमपि भवति खलु इति पृच्छति। पश्यतु, कथं सर्वेषां हि भावविकाराणां जनिलक्षणो भावविकारो मूलम्। जननम् इत्यपि एक भावविकारः एव। जन्मोत्तरकालभाविनः अन्ये सर्वे भावविकाराः विनाशान्ताः। विनाशात् परो न कश्चित् अस्ति भावविकारो भावाभावात् सति धर्मणि धर्मा भवन्ति। तदा वदति अतः अन्त्यभावविकाराभावानुवादेन पूर्वभाविनः सर्वे भावविकाराः प्रतिषिद्धाः भवन्ति सह कार्यैः। इत्युक्ते एकवस्तु तस्य निर्माणम् अभवत् इति चिन्तयति, तस्य अन्तिमविकारः पर्यन्तं तस्य पूर्वसर्वभावविकारमपि, इत्युक्ते अन्तिम तस्य विकारः अपि, तस्य भावविकारः अपि पूर्वविकारैः सह सम्पूर्णं तत्र नाशं प्राप्नोति। तस्मात् सर्वभूतैः वैलक्षण्यम् अत्यन्तम् एव परमेश्वरस्य सिद्धम्। निर्विशेषत्वम् एकत्वं च यः एवं यथोक्तं परमेश्वरं पश्यति सः पश्यति इति साधयति। इत्युक्ते सर्वभूतेषु परमेश्वरात् अत्यन्तं भिन्नं यद्यदस्ति तत्सर्वं परमेश्वरः तु सः तु एकः एव, तस्य कोऽपि भेदः न भवति, तस्य भावविकाराः न भवन्ति, तत्पूर्वमपि न आसीत्। कः तादृशदर्शनं प्राप्नोति, कः तादृश अवगमनं प्राप्नोति, सः एव यथार्थदर्शनं प्राप्तवान् इति अत्र वदति। इत्युक्ते कः अर्थः अवगन्तव्यः? यत्र इदानीं वयं वस्तूनि वयं पश्यामः, तत्र सर्वत्रापि भावविकाराः भवन्ति, किन्तु यदा तस्य नाशः भवति तदनन्तर कोऽपि भावविकारः न भवति। तत्पूर्वं ये भावविकाराः आसन् तदपि अन्तिमभावविकारः अपि सर्वम् अपि एकत्र एव समापनं प्राप्नोति। अनन्तरं कोऽपि विकारः तत्र न भवति।
तत् पूर्वमपि किम् आसीत् तदेव अनन्तरमपि भवति। तस्य अवगमनं यः प्राप्नोति सः एव यथार्थदर्शनं प्राप्नोति। इत्युक्ते इदानीं पश्यतु, अस्माकं मनुष्यशरीरम् इति चिन्तयतु। तत्र सामान्यतया अस्माकं शरीरमस्ति, तस्य भिन्नभिन्नविकाराः भवन्ति। वयम् एव अवगच्छामः, बाल्यमस्ति, कौमारमस्ति, यौवनमस्ति, एतत् सर्वं वयम् अनुभोक्तुं शक्नुमः, द्रष्टुम् अपि शक्नुमः। किन्तु बाल्ये अपि यौवने अपि मरण अनन्तरमपि अथवा वार्धक्ये अपि एतस्य शरीरस्य त्याग अनन्तरमपि किमपि अवशिष्यते खलु, तदेव वस्तुतया पूर्वमपि आसीत्। तस्य चैतन्यकारणेन एव, तस्य सान्निध्यकारणेन एव एतत् सर्वम् अभवत्। तत् सान्निध्यं नास्ति चेत् अन्यत् किमपि नास्ति, कोऽपि विकारः तत्र न भवति इति तस्य सामान्यः अर्थः। तत्र पुनः अपि पूर्वपक्षी पृच्छति, ननु सर्व अपि लोकः पश्यति, किं विशेषेण इति? एतत् सर्वत्र सर्वे पश्यन्ति किल, तद् विशेषेण एकः इति किमर्थं वदति? पश्यतु, ननु सर्वः अपि लोकः पश्यति, किं विशेषेण इति? तदा तस्य समाधानं वदति, सत्यं पश्यति, किन्तु विपरीतं पश्यति। सर्वे पश्यन्ति, सर्वे किं पश्यन्ति? सर्वे तस्य विपरीतमेव पश्यन्ति। अतो तेन कारणेन किं? तस्य समापनं भवति, तस्य नाशः भवति इत्यपि चिन्तयन्ति। स एव पश्यति, यः तत् नास्ति इति, एतस्य यत् अस्ति तस्य नाशः नास्ति इति यः यथार्थम् अवगच्छति। इदानीं मरणं भवति इत्युक्ते तत्र किं गतं? केवलं शरीरम् एव, शरीरस्य एव नाशः। तत्र आत्मा इति यदस्ति तत् अस्ति एव, तस्य नाशः न अभवत् इति यस्य अवगमनं भवति, तस्य एव यथार्थ अवगमनं भवति। लोके सर्वे पश्यन्ति खलु इति पृष्टवन्तः, तत्र विशेषेण किं वक्तव्यम् इति। तदा वदति, लोके सर्वे कथं पश्यन्ति? लोके सर्वे अपि विपरीतरीत्या एव पश्यन्ति। इत्युक्ते जननं भवति, मरणं भवति इत्येव सर्वे अवगच्छन्ति खलु। तस्य विवरणं करोति, यथा तिमिरदृष्टिः अनेकं चन्द्रं पश्यति, तम् अपेक्ष्य एकचन्द्रदर्शी विशिष्यते, स एव पश्यति इति। तथा एव इह अपि एकम् अविभक्तं यथोक्तम् आत्मानं यः पश्यति, सः विभक्तेकात्म विपरीतदर्शिभ्यो विशिष्यते, स एव पश्यति इति। तत्र उदाहरणसहितं वदति, यदा तिमिरम् इति नेत्ररोगः भवति, सः कथं पश्यति? सः आकाशे वस्तुतः एकः एव चन्द्रः अस्ति, किन्तु सः अनेकाः सन्ति इति, अनेक चन्द्राः सन्ति इति सः पश्यति। किन्तु यस्य रोगः नास्ति, यः यथार्थरूपेण पश्यति, सः एकमेव चन्द्रं पश्यति। तत्र एव दर्शनस्य भेदः इति वदति। तादृशरीत्या एव अत्र अविभक्तम् एकम् आत्मानं यः पश्यति, सः एव यथार्थदर्शनं प्राप्नोति। विभक्तम् अनेकम्, एकैकत्र एकैक आत्मा भिन्नं भिन्नम् अस्ति इति यः पश्यति, तस्य दर्शनं सम्यक् न भवति इति विवरणम्।
इतरे पश्यन्तः अपि न पश्यन्ति विपरीतदर्शित्वात् अनेकचन्द्रदर्शिवत् इत्यर्थः। उदाहरणसहितं यदा तिमिरबाधितः अनेकान् चन्द्रान् सः पश्यति तादृशरीत्या तस्य दर्शनं सम्यक् दर्शनं नास्ति। तादृशरीत्या अत्रापि परमात्मदर्शनं यः न प्राप्तवान् सः तस्य दर्शनं सत्यं नास्ति, यथार्थदर्शनं नास्ति इत्यर्थः। यथोक्तस्य सम्यक् दर्शनस्य फलवचनेन स्तुतिः कर्तव्या इति श्लोकः आरभ्यते। यथार्थदर्शनं तस्य फलं तत् उक्त्वा अग्रिमश्लोकः अत्र उच्यते। यथार्थदर्शनं कथम् इति बोधयितुमेव अग्रिमश्लोकस्य कथनम् इति उक्त्वा भाष्यम् अत्र समापयति। इदानीं पश्यतु, समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति। अस्य सामान्य विवरणम् अत्र कृतवन्तः। अग्रिमश्लोकस्य पठनं कुर्मः। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिम्। समं पश्यन् हि सर्वत्र समवस्थितम् ईश्वरं न हिनस्ति आत्मना आत्मानं ततः याति परां गतिम्। समं पश्यन् हि सर्वत्र समवस्थितम् ईश्वरं न हिनस्ति आत्मना आत्मानं ततः याति परां गतिम्। समम् इत्युक्ते समानं, समानरीत्या। पश्यन् यः समानम् इति अवलोकयति अथवा सः कः तादृशरीत्या अवगच्छति सः हि सर्वत्र सः सर्वस्थानेषु समवस्थितं सर्वत्र विद्यमानम् ईश्वरम्। अत्र सर्वत्र ईश्वरः इत्युक्ते परमात्मा इति अर्थे अत्र दत्तमस्ति। परमात्मानं न हिनस्ति न पीडयति आत्मना स्वेन आत्मानं स्वम् आत्मना आत्मानं ततः याति तदनन्तरं गच्छति परां गतिं प्रकृष्टां गतिम्। परां गतिम् इत्युक्ते श्रेष्ठ गति प्रकृष्टां गतिं सः प्राप्नोति सः तत्र गच्छति। समं पश्यन् हि सर्वत्र
സമവസ്ഥിതമീശ്വരം നഹി നസ്ത്യാത്മനാത്മാനം തതോ യാതി പരാം ഗതിം. തസ്യ അന്വയഃ സർവത്ര സമവസ്ഥിതം ഈശ്വരം സമം പശ്യൻ ഹി ആത്മനാ ആത്മാനം ന ഹിനസ്തി തതഃ യാതി പരാം ഗതിം. സമം പശ്യൻ ഹി സർവത്ര സർവത്ര സമവസ്ഥിതം ഈശ്വരം സമം പശ്യൻ ഹി ആത്മനാ ആത്മാനം ന ഹിനസ്തി തതഃ യാതി പരാം ഗതിം. താത്പര്യം സർവേഷു പ്രാണിഷു സമം പശ്യൻ ഹി സർവത്ര സർവേഷു പ്രാണിഷു വർത്തമാനം ഇമം പരമാത്മാനം യഹ സമഭാവേന സമവസ്ഥിതം ഈശ്വരം യഹ സമഭാവേന പശ്യതി സഹ നഹി ആത്മനാ ആത്മാനം ഹിംസിതും പ്രഭവതി ന ഹിനസ്ത്യാത്മനാത്മാനം ന ഹിനസ്ത്യാത്മനാത്മാനം ഇത്യുക്തെ സഹ നഹി ആത്മനാ ആത്മാനം ഹിംസിതും പ്രഭവതി. കാരണം കിം ഭേദ അഭാവാത് ഭിന്നം നാസ്തി ഇതി കാരണേന ഭേദാഭാവാത് താദൃശഃ ഭേദജ്ഞാനരഹിതഃ മുക്തിം പ്രാപ്നോതി തതോ യാതി പരാം ഗതിം. താദൃശഃ കിം പ്രാപ്നോതി മുക്തിം പ്രാപ്നോതി. കാരണം കിം ഭേദഃ നാസ്തി ഇതി അവഗമനേന സർവം സമാനം ഇതി ബോധഃ യഥാ ഭവതി തദാ ആത്മനാ ആത്മാനം ഹിംസിതും ന പ്രഭവതി. തത്ര കഥം കരോതി തത് ഭിന്നം നാസ്തി ഇതി അവഗമനം ഭവേത് താദൃശ ജ്ഞാനം ഭവേത്. പശ്യതി ഇതി അഥവാ അവഗച്ഛതി ഇതി അഥവാ അനുഭവതി ഇതി വാ സർവമപി സമാനരീത്യാ ഏവ അത്ര വദതി. അത്ര അനുഭൂയ ഏവ ഏതത് സർവം അവഗന്തും ശക്യത്തെ. സർവം സമാനം ഇതി യസ്യ അനുഭവഃ ഭവതി തേന കിം ന ക്രിയത്തെ തേന ആത്മനാ ആത്മാനം സഹ കിമപി കർത്തും ന ശക്നോതി ഹിംസിതും സഹ ന പ്രഭവതി തേന കർത്തും ന ശക്യത്തെ. താദൃശം ഭേദ അഭാവ കാരണേന സർവത്രാപി സർവ ദുഃഖസ്യാപി സർവവിധ കഷ്ടസ്യാപി കാരണം കിം ഭേദ ഭാവന ഏവ ഭേദഃ അസ്തി ഇതി ചിന്തന കാരണേന ഏവ താദൃശം ഭവതി ഇതി അത്ര വദതി. താദൃശ ഭേദജ്ഞാനരഹിതഃ മുക്തിം പ്രാപ്നോതി. പശ്യതു താത്പര്യം ഏകവാരമപി പശ്യാമः. സർവേഷു പ്രാണിഷു വർത്തമാനം ഇമം പരമാത്മാനം യഹ സമഭാവേന പശ്യതി സഹ നഹി ആത്മനാ ആത്മാനം ഹിംസിതും പ്രഭവതി ഭേദാഭാവാത് താദൃശഃ ഭേദജ്ഞാനരഹിതഃ മുക്തിം പ്രാപ്നോതി. സമം പശ്യൻ ഹി സർവത്ര സമവസ്ഥിതമീശ്വരം ന ഹിനസ്ത്യാത്മനാത്മാനം തതോ യാതി പരാം ഗതിം. കിം വദതി കഃ മോക്ഷം പ്രാപ്നോതി യസ്യ യഥാർത്ഥ അവഗമനം ഭവതി യസ്യ യഥാർത്ഥ ജ്ഞാനം ഭവതി യഹ സമ്യക് അനുഭൂതവാൻ സഹ ഏവ ജ്ഞാനം പ്രാപ്നോതി. കിം അനുഭൂതവാൻ സമം സർവത്ര സർവേഷു പ്രാണിഷു വർത്തമാനം പരമാത്മാനം സഹ സമഭാവേന പശ്യതി. ശരീരസ്യ അഥവാ അന്യ ഭേദാൻ
विहाय ततोपि अग्रे आत्म इति यदस्ति तदेव सः सर्वत्र द्रष्टुं यदा समर्थः भवति तादृश अनुभवं यः प्राप्नोति तस्य कदापि कष्टं न भवति, तस्य दुःखं न भवति। सः कारणं भेदज्ञानरहितः सः, तस्मात् सः मुक्तः अस्ति, सः मोक्षं प्राप्नोति इति तस्य श्लोकस्य सामान्यः अर्थः। भाष्ये किं वदति इति पश्यामः। सामान्य अर्थ अवगमनानन्तरं वयं भाष्यं पश्यामः चेत् किञ्चित् अस्माकमपि अवगमनं भवति। समं पश्यन् उपलभमानो हि यस्मात् सर्वत्र सर्वभूतेषु समवस्थितं तुल्यतया अवस्थितं ईश्वरम् अतीतान्तरश्लोकोक्तलक्षणम् इत्यर्थः। समं पश्यन् किं न हिनस्ति हिंसां न करोति आत्मना स्वेन एव स्वम् आत्मानं ततः ततहिंसनात् याति परां प्रकृष्टां गति इत्युक्ते तस्य नाम एव मोक्षः, मोक्षाख्यां गतिं सः प्राप्नोति। तस्य कः अर्थः? समं पश्यन् इत्युक्ते समरीत्या सर्वं समानम् इति सः पश्यति इति कारणेन तादृश साक्षात्कारं सः प्राप्नोति इति कारणेन सर्वजन्तुषु अपि समानरीत्या परमात्मा अस्ति इति कारणेन ईश्वरः इत्युक्ते तादृशः समरीत्या सर्वत्र तिष्ठति तदेव इति सः अनुभवति इति कारणेन आत्मना इत्युक्ते स्व आत्मना इत्येव तदेव स्वम् एव स्वस्य एव आत्मना आत्मनः एव क्षतं न करोति, द्रोहं न करोति। इत्युक्ते आत्मद्रोहं भवति सर्वम् अपि इति अवगच्छति। यस्य कस्यापि द्रोहं करोति चेत् तत्सर्वम् आत्मद्रोहमेव भवति। कारणं सर्वत्र समानम् एव चैतन्यं, समानम् एव अस्ति, सर्वं समानमेव इति सः अनुभूतवान्, सः अवगतवान्। तेन कारणेन सः किं प्राप्नोति इति वदति? श्रेष्ठ अत्युत्तमस्थितिः अस्ति, तस्य नाम एव मोक्ष। तादृशीं गतिं तादृशलक्ष्यं सः प्राप्नोति इति वदति। अनन्तरं तदा संशयः आगच्छति। तदा पूर्वपक्षी पृच्छति, ननु न एव कश्चित् प्राणी स्वयं स्वम् आत्मानं हिनस्ति, कथम् उच्यते अप्राप्तं न हिनस्ति इति? यथा न पृथिव्याम् अग्निः चेतव्यो न अन्तरिक्षे, तैत्तिरीय उपनिषदि एवमस्ति इति वदति। किं पृच्छति सः? अस्मिन् प्रपञ्चे कोऽपि स्वं न हिनस्ति, कोऽपि स्वस्य द्रोहं न करोति किल, तद् किमर्थं वदति? तद् अप्रसक्तमस्ति किल इति पृच्छति। तत्र तैत्तिरीयतः एकं मन्त्रं वदति। किं वदति? यथा न पृथिव्याम् अग्निः चेतव्यो न अन्तरिक्षे, अग्नि भूमौ अथवा अन्तरिक्षे अपि आकाशे अपि तस्य ज्वालनं न करणीयं खलु इति पृच्छति। इत्युक्ते स्वस्य उपद्रवं न करोति, अन्यत्रापि न करोति, तत् सत्यमेव, किन्तु किमर्थं तत् विशेषेण तस्य परामर्शं करोति? तदा
तस्य उत्तररूपेण वदति न एष दोषः अज्ञानम् आत्मतिरस्करणोपपत्तेः सर्वो हि अज्ञः अत्यन्तप्रसिद्धं साक्षात् अपरोक्षात् आत्मानं तिरस्कृत्य अनात्मानम् आत्मन्येव परिगृह्य तम् अपि धर्माधर्मौ कृत्वा उपात्तम् आत्मानं हत्वा अन्यम् आत्मानम् उपादत्ते नवम् तं च एवं हत्वा अन्यम् एवं तम् अपि हत्वा अन्यम् इति एवं उपात्तम् आत्मानं हन्ति इति आत्मना सर्वः अज्ञः। तस्य समाधानरूपेण वदति तादृशः दोषः अत्र न भवति एतस्मिन् कथने, कारणं सर्वे अज्ञानिनः अज्ञानेन यद् आवृतमस्ति यद् प्रसिद्धं यद् सत्यम् आत्मा यदस्ति तस्य तिरस्करणं कृत्वा तस्य अवगणनां कृत्वा यत् अनात्मम् अस्ति तदेव आत्मा इति सर्वे चिन्तयन्ति। तत्र धर्मकार्याणि सर्वं कृत्वा ते आत्मनः अवगणनां कृत्वा नूतनं कुर्वन्ति, तस्य अवगणनां कृत्वा पुनः नूतनं स्वीकरोति, एकैकम् अपि त्यक्त्वा अन्यत् एकैकस्य तिरस्करणं कृत्वा अन्यत् स्वीकृत्य अग्रे गच्छन्ति, एकस्य पृष्ठतः गच्छति इत्यर्थः। तस्मात् एकरूपी यदा आत्मा अस्ति तस्य तिरस्करणं सर्वे कुर्वन्ति। कारणं किम्? अज्ञानेन। तेन कारणेन एव एवम् उक्तवन्तः इति वदति। यतु परमार्थात्मा असौ अपि सर्वदा अविद्यया हतः इव विद्यमानफलाभावात् इति सर्वे आत्महनः एव अविद्वांसः। यद् परमार्थरीत्या यः आत्मा अस्ति तदपि अज्ञानकारणेन मूलम् अपि त्यक्त्वा ते अन्यस्य अन्वेषणं कुर्वन्तः, अन्यस्य चिन्तनं कुर्वन्तः भवन्ति। तेन कारणेन तत् सम्यक् न भवति इत्यर्थः। इत्युक्ते यः आत्मा यदस्ति तस्य अज्ञानम् अस्ति इति कारणेन ते सर्वे किं कुर्वन्ति? तस्य अस्तित्वं नास्ति इति विचिन्त्य सर्वे आत्मनः इत्युक्ते यद् आत्मा इति ते चिन्तयन्ति तस्य हननं कुर्वन्तः भवन्ति, अवगणनां कुर्वन्ति इत्यर्थः। अग्रे अपि वदति यः तु इतरो यथोक्तात्मदर्शी स उभयथा अपि आत्मना आत्मानं न हिनस्ति न हन्ति ततो याति परां गतिं यथोक्तं फलं तस्य भवति इत्यर्थः। इत्युक्ते अत्र यद् उक्तवन्तः तादृशरीत्या यः आत्मदर्शी अस्ति, यः ज्ञानी अस्ति, सः किं प्राप्नोति? सः अध्यारोपकारणेन वा कुत्रापि आत्मा इति अनात्मनि सः न पश्यति। तस्मात् सः आत्मना आत्मानं न हन्ति। तेन कारणेन सः परमलक्ष्यं प्राप्नोति। एवमेव यद् प्रस्थापितं फलं प्राप्नोति इति वदति। सर्वभूतस्थं ईश्वरं समं पश्यन्
न हिनस्ति आत्मना आत्मानम् इति उक्तम् तत् अनुपपन्नम् स्वगुणकर्म वैलक्षण्य भेद भिन्नेषु आत्मसु इति एतत् आशंक्य आह सर्वभूतेषु अपि सर्वत्रापि यः ईश्वरः अस्ति समरूपेण यः अस्ति सः आत्मनः आत्मानं पश्यति एकैकस्य गुणकर्म कारणेन विविध आत्मानः सन्ति इति ते पश्यन्ति तत् अस्माकम् अज्ञानकारणेन एव इति विचिन्त्य अग्रिमश्लोकस्य कथनं भवति कथं तादृशदर्शनं भवति इति वदन्ति कथं तदपि पश्यामः प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मान अकर्तारं स पश्यति पुनः पुनः भिन्न भिन्न रीत्या कथं साक्षात् दर्शनं भवति इति अत्र साधयन्नस्ति प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति पदच्छेदः प्रकृत्या एव प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानमकर्तारम् इत्युक्ते तथा आत्मानम् अकर्तारम् सः पश्यति पदानि प्रकृत्या एव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति यथा आत्मानम् अकर्तारं सः पश्यति प्रकृत्या इत्युक्ते अत्र कः अर्थः मायया इत्यर्थः एव च प्रकृत्या एव मायया एव कर्माणि इत्युक्ते कार्याणि अत्र भिन्न भिन्न कार्याणि वयं कुर्मः तानि क्रियमाणानि निवर्त्यमानानि अत्र क्रियमाणानि सर्वाणि कार्याणि सर्वकर्माणि यः यः जनः पश्यति अवलोकयति तथा आत्मानं तथा एव स्वम् अकर्तारम् अकर्ता इति सः पश्यति सः जनः अवलोकयति सः एव यथार्थदर्शनं प्राप्नोति एतत् सर्वम् आत्मा एव करोति इति नास्ति एतत् सर्वं केन कारणेन भवति मायया भवति प्रकृत्या भवति इति यस्य अवगमनं भवति यः आत्मा अस्ति परमात्मा अस्ति चैतन्यम् अस्ति पुरुषः इति यद् वदामः तत् तत्रैव तिष्ठति किन्तु तस्य सान्निध्येन सान्निध्यमात्रेण माया कारणेन एव एतत् सर्वं भवति तस्मात् मायायाः अग्रे यः गन्तुं शक्नोति सः यथार्थरूपेण तत्र यद् तिष्ठति तत् सः पश्यति तस्य अवगमनं तस्य भवति तादृश अवगमनं भवति चेत् एतत् सर्वं समानमेव अस्ति इति यः अवगच्छति यस्य ज्ञानं भवति यस्य अनुभूतिः तादृशः भवति सः पुनः भेददर्शनं तस्य नास्ति भेददर्शनं नास्ति चेत् सः दुःखं कष्टं न अनुभवति सः मुक्तिं प्राप्नोति प्रकृत्यैव च कर्माणि क्रिया प्रकृत्यै च कर्म प्रकृत्यैव च कर्माणि
क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् तथात्मानमकर्तारं स पश्यति आत्मानम् अकर्तारम् इति यः पश्यति सः एव यथार्थदर्शनं प्राप्नोति। यः कर्म अन्वयः यः कर्माणि प्रकृत्या एव च क्रियमाणानि पश्यति तथा आत्मानम् अकर्तारं सः पश्यति। प्रकृत्यैव च कर्माणि पश्यतु यथा पुरुषः भिन्नत्वेन दृश्यमानान् स्थावरजङ्गमान् सर्वान् प्रलयकाले एकस्यामेव प्रकृतौ तोष्टन्तीति पर्यालोचयति यदा च सृष्टिकाले पुनः तस्याः एव प्रकृतेः एते भिन्नाः स्थावरजङ्गमाः सम्भवन्ति इत्यपि पर्यालोचयति तथा सः प्रकृतितः अतिरिक्तः इति जनान् ब्रह्मत्वं प्राप्नोति। इत्युक्ते एतत् सर्वमेव कुतः एतस्य सर्वस्य आरम्भः तस्य कारणं किम् कुत्र गत्वा अन्तिमकाले एतत् सर्वं लयं प्राप्नोति सर्वविध भावविकाराणामपि उत्पत्तिः कुतः केन कारणेन इति अवगमनं तत्सर्वमपि कुत्र गत्वा लयं प्राप्नोति तस्यापि अवगमनं भवति तत्सर्वम् एकमेव इति सः अवगन्तुं शक्नोति। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः एतत् सर्वं मायाकारणेन एव प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति। एतत् सर्वं प्रकृत्या एव मायाकारणेन एव भवति। आत्मा पुरुषः यदस्ति तत् अकर्तारम् अस्ति तत् तत्रैव समानरीत्या सर्वदा तिष्ठति इति यः अवगच्छति सः एव यथार्थ अवगमनं प्राप्नोति इति तस्य सामान्यः अर्थः। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति। तस्य भाष्यम् अधिकं किमपि तस्य नास्ति। प्रकृत्या इत्यस्य विवरणं कृतं तदेव अस्ति। प्रकृतिः भगवतो माया त्रिगुणात्मिका मायां तु प्रकृतिं विद्यात् इति श्वेताश्वतर उपनिषत् मध्ये अस्ति इति मन्त्रवर्णात् तया प्रकृत्या एव च न अन्येन महदादिकार्यकारणाकारपरिणतया कर्माणि वाङ्मन काय आरभ्यानि क्रियमाणानि निर्वर्त्यमानानि सर्वशः सर्वप्रकारैः यः पश्यति उपलभते तथा आत्मानं क्षेत्रज्ञम् अकर्तारं सर्वोपाधि विवर्जितं सः पश्यति सः परमार्थदर्शी इति अभिप्रायः निर्गुणस्य अकर्तुः निर्विशेषस्य आकाशस्य इव भेदे प्रमाणानुपपत्ति इत्यर्थः। अस्माकम् अवगमनार्थं दृश्यमानानि उदाहरणानि स्वीकृत्य तत्र वदति। अत्र वयम् अद्य समापयामः। अग्रिमसप्ताहे अवशिष्टं पश्यामः। सर्वेषां प्रणामाः। धन्यवादः महोदय। धन्यवादाः।
धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः धन्यवादः प्रणमामि धन्यवादः महोदय। सर्वेषां धन्यवादाः धन्यवादाः। शुभदिनं। धन्यवादः शुभदिनं धन्यवादः विवेकजी।